स्वस्ति स्त्रीगणनायकं गजमुख मोरेश्वरासिद्धिदं बल्लाळो मुरुडविनायकमः गिरिजात्मक सुवरन्द विघ्नेश्वरम् ओझरम् ग्रामो ञ्जन संस्थितमगणपती कुर्या सदा मङ्गलं शुभलग्न सावधान राजाभिमक रुक्मिनी सनयि देखो करी। हि कन्या सगुणा वरा नृपवरा कवनासिम्या देगिजे आता एक विचार कृष्ण त्यासी रुक्मी पुत्र वडील त्यांसी पुसने कुर्या सदा मङ्गलं शुभलग्न सावधान गङ्गा सिन्धुसरस्वती च यमुना गोदावरी नर्मदा, कावेरी शरयु महेन्द्रतनया चर्मन्वती वेदिका क्षिप्रावेत्रवती महासूरनदी ख्यातागया गण्डकी पूर्णार्तपूर्णजले समुद्रसहिता कुर्या सदा मङ्गलं सावधान। रामो राजमणि सदा विजयते राम रमेश भजे। रामेना विहता निशाच्चमु रामाय तस्मै नमः रामान्नास्ति पारायणपरतर रामस्य दासोऽहम रामे चित्तलय सदा भवन्तु मे कुर्यात् सदा मङ्गलं शुभलग्न सावधान कस्तूरि तिलकललाटपटले वक्षस्थले कौस्तुभ नासाग्रे वरमुक्तिककरतले करे कङ्कनम सर्वाङ्गे हरिचन्दन सुललितकण्ठे च मुक्तावली गोपस्त्री परिवेष्टितो विजतये पुर्यात् सदा मङ्गलं शुभलग्न सावधाना लक्ष्मी कौस्तुभ पारिजातकसुरा धन्वन्तरेश्वचन्द्रमा गाव कामदुधा सुरेश्वर गजो ब्रह्मादिदेवाङ्गणा अश्वसप्तमुखो विषमहरिधनुः शङ्खोऽमृत चाम्बुधे चतुर्दश चतुर्दशप्रतिदिनं कर्वेत्तु भो मङ्गलम् शुभलग्न सावधान। आता सावध सावधान घटिका सम्पूर्ण आलिभरुण भावे सद्गुरुषी भजा गलबला कोणी नकाहो करु चिन्ता कुल वे कुलदेवतास हृदयी एकाग्रचित्ति असा वेदि चा असा कुर्यात् सदा मङ्गलम् शुभलग्न सावधान्